विश्वम् दर्पणदृश्यमाननगरे तुल्यम् निजान्तर्गतम् पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया यत्साक्षात् कुनुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये बीजस्यान्तरिवाङ्कुरो जगदिदम् प्राङ्निर्विकल्पम् पुनः मायाकल्पितदेशकालकलना वैचित्र्यचित्रीकृतम् मायावेव विजृम्भयत्यपि महा योगी वयस्वेच्छया तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये यस्यैव स्फुरणम् सदात्मकम् असत्कल्पार्थकम् भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रिता यत्साक्षात्करणात् भवेद् न पुनरावृत्तिर्भवाम्बोनिधौ तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये नानाछिद्रघटोदरस्थितमहा दीपप्रभाभास्वरम् ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिः स्पन्दते जानामीति तमैव भान्तम् अनुभात्येतत्समस्तम् जगत् तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये देहम् प्राणमपीन्द्रियाण्यपि चलाम् बुद्धिम् च शून्यम् विदुः स्त्रीबालान्धजडोपमास्त्वहमिति भ्रान्ता भृशम् वादिनः मायाशक्तिविलासकल्पितमहा व्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये राहुग्रस्तदिवाकरेन्दुसदृशः मायासमाच्छादनात् सन्मात्रकरणोपसंहरणतः यो भूत्सुषुप्तः पुमान् प्रागस्वाप्समिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्वस्थास्वपि व्यावृत्तास्वनुवर्तमानम् अहमित्यन्तःस्फुरन्तम् सदा स्वात्मानम् प्रकटीकरोति भजताम् यो मुद्रया भद्रया तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये
विश्वम् पश्यति कार्यकारणतया स्वस्वामि सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्राद्यात्मना भेदतः स्वप्ने जाग्रति वाय एष पुरुषः मायापरिभ्रामितः तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये। भूरम्भांस्यनलो निलोम्बरमहर्नाथो हिमांशुः पुमान् इत्याभाति चराचरात्मकमिदम् यस्यैव मूर्त्यष्टकम् नान्यत्किञ्चन विद्यते विमृशता यस्मात्परस्मात् विभोः तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये। सर्वात्मत्वमिति स्फुटीकृतमिदम् यस्मादमुष्मिंस्तवे तेनास्य श्रवणात् तदर्थमननात् ध्यानाच्च सङ्कीर्तनात् सर्वात्मत्वमहाविभूतिसहितम् स्यात् ईश्वरत्वम् स्वतः सिद्ध्येतत्पुनरष्टधा परिणतम् च ऐश्वर्यमव्याहतम् वटपिटपि समीपे भूमिभागे निषण्णम् सकलमुनिजनानाम् ज्ञानदातारमारात् त्रिभुवनगुरुमीशम् दक्षिणामूर्तिदेवम् जननमरणदुःखच्छेददक्षम् नमामि। ॐ मौनव्याख्या प्रकटितपरब्रह्मतत्त्वम् युवानम् वर्षिष्टान्ते वसदृशिगणैः आवृतम् ब्रह्मनिष्ठैः आचार्येन्द्रम् करकलितचिन्मुद्रमानन्दरूपम् स्वात्मा रामम् उदितवदनम् दक्षिणामूर्तिमीडे। चित्रम् वटतरोर्मूले वृद्धा शिष्या गुरुर्युवा गुरोस्तु मौनम् व्याख्यानम् शिष्यास्तु छिन्नसंशयाः निधये सर्वविद्यानाम् भिषजे भवरोगिणाम् गुरवे सर्वलोकानाम् दक्षिणामूर्तये नमः। ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। चिद्घ्नाय महेशाय वटमूलनिवासिने सच्चिदानन्दरूपाय दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय
दक्षिणामूर्तये नमः।